ओम श्री गुरुभ्यो नमः। हरि ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षष्ठमं स्कन्दं द्वाविंशतं दशकम् अजमिलोपाख्यानम्। अजामिलो नाम महीसुरपुरा चरन् विभो धर्मपथान् गृहाश्रमी गुरोर्गिरा काननमेत्य दृष्टवान् सुदृष्टशीलान् कुलटां मदाकुलां स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तयां समारमन् अधर्मकारी दशमी भवन् पुनः ददौ भवन्नामयुते सुते रतिं समृत्युकाले यमराज किङ्करान् भयङ्करान् स्त्रीनभिलक्षयन्मभिया पुरामनत्वत्स्मृतिवासना बला जुहाव नारायण नामकं सुतं दुराशयस्यापि तदात्मनिग्रता दुराशयस्यापि तदात्मनिर्गता त्वदीयनामाक्षरमात्रवैभवात् पुरोऽभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः अमुञ्च सम्पश्च विकर्षतो भटान् विमुञ्चते त्यारुरुदुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलं न्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि वो दण्डनमस्ति पंडिताः न निष्कृतिं किं विदिता भवद्वशाम् इति प्रभो त्वत्पुरुषा भभाशिरे श्रुतिस्मृतिभ्यो विहिता व्रतादयः पुनन्ति पापन्न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति द्वयीमिति प्रभो त्वत्पुरुषा भभाशिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृति कृता यदग्रहिन्नाम भयाकुलो हरेः तिथि प्रभो त्वत्पुरुषा भभाशिरे नृणाम बुद्ध्यापि मुकुन्द कीर्तनं दहत्य गौगान् महिमास्य तादृशः यथाग्निरेन्दासि यथौषधं गदाम् इति प्रभो त्वत्पुरुषा भभाशिरे इति भटैरपाश्रुते भवत्पटाञ्च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्प्रदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्ष दुश्चकैः सदेव वातालयनाथ पाहि माम् इति अजामिलोपाख्यानं नाम द्वाविंशतितं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ दक्षचरितं चित्रकेतुपाख्यानं नाम त्रयोविंशतितमं दशकं नाम प्राचेतसस्तु भगवन्न परो हि दक्षः त्वत्सेवनवृदित सर्गविवृद्धिकामः आविर्बभूवि तदा लसदष्टबाहुः तस्मै वरं ददित तां च वधूमसिग्नीं तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच चापं भक्तोत्तमस्त्वऋषिरनुग्रहमेव मेने षष्ट्या ततो दुहितभिसृजतौ कुलौघान् दौहित्रसूनुरततस्य स विश्वरूपः स्वस्तोत्रवर्मितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्यूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसौ प्रभावात्
लब्धैकपुत्रमत तत्र हते सपत्नी सङ्गैर्यमुह्यदव शस्तव माययासौ तं नारदस्तु सममङ्गिरिसार्दयालुः सम्प्राप्य तावदुपदश्च सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा द्वदर्शन विधौ नृपतिं न युक्ता स्तोत्रं च मन्त्रमपि नारदतोत लब्ध्वा तोषाय शेषवपुषो ननुते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठ मतिरन्वभजं भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः दत्तात् दत्वात्मतत्त्वमनुगृह्य तिरोदधाता त्वद्भक्तमौलिरथसोऽपि च लक्ष्य लक्ष्यं वर्षाणि हर्षुलमना भुवनेषु कामं संगापयन् गुणगणं तव सुन्दरीभिः संगातिरेकरहितो ललितं चचार अत्यंत संग विलयाय भवत्प्रणुन्नः नूनं स्वरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नु मयाभिषेपे निःसभ्रमस्त्वयमया चितचापमोक्षः यत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि भ्रममपास्य गतं पदन्ते त्वत्सेवनेन दितिरिन्द्रवधोत्यथापि तन्पात्र्यु तेन्द्र सुहृदो मरुतो बिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्तव मवमां पवनालयेश इति दक्षचरितं चित्रोकेतुपाख्यानं नाम त्रयोविंशतितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते धन्यवाद भगिनी।